ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र समासाश्रयविधिप्रकरणे भवामः। अस्य समासाश्रयविधिप्रकरणस्य 24 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः करणे लक्षणस्याविष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकस्य इति अस्य सूत्रस्य पठनं कृतम्। अस्य सूत्रार्थः द्विगुणाकरणः इति उदाहरणम् अपि च सूत्रे निषेधविषयः यः उक्तः, नाम विष्टादयः शब्दाः यदि पूर्वपदत्वेन भवन्ति तर्हि तेषां तु दीर्घो न भवति। अतः तत्र शोभनकरणः नैव विष्टकरणः, अष्टकरणः, पञ्चकरणः, मणिकरणः, भिन्नकरणः, छिन्नकरणः, छिद्रकरणः, स्रुवकरणः, स्वस्तिककरणः इति इमानि एव तत्र रूपाणि भवन्ति। दीर्घः अत्र न भवति इति अस्माभिः विचारः कृतः। तदनन्तरम् अस्माभिः न हि वृत्तिवृषिव्यधिरुचिसहितनिषुक्वौ इति सूत्रस्य आरम्भः कृतः। अस्य सूत्रस्य सूत्रार्थः दृष्टः। कुबन्तेषु एषु परेषु, एषु नाम एषु धातुषु परेषु पूर्वपदस्य दीर्घः भवति। तत्र च अस्माभिः उपानत्, नीवृत्, प्रावृत्, मर्मावित्, नीरुक्, अभीरुक् इति इमानि रूपाणि निर्मितानि। नाम न हि वृत्ति वृषि व्यधि रुचि इति एतान् धातूनादाय अस्माभिः तत्र रूपाणि साधितानि। इदानीं वयम् अग्रिमम् उदाहरणं द्रक्ष्यामः। अग्रिमं च कुयन्तं धातुं स्वीकरिष्यामः। अग्रिमः धातुः दृश्यते तत्र सूत्रे सहि इति। अस्तु, एवञ्च गतपाठे अस्माभिः एतावन्तः विषयाः पठिताः। अस्तु, इदानीं सः इति कुय्बन्तं धातुं स्वीकृत्य पञ्चविंशस्य अस्य तत्र समासाश्रयविधिप्रकरणस्य वयम् आरम्भं कुर्मः। तर्हि सहि इति अग्रे दृश्यते सूत्रे। सहि अर्थात् सः इति धातुः। सः इति धातोः अपि मूले कः धातुः इति चेत् शहमर्षणे व्याख्याता कथयिष्यति। गतपाठे अन्तिमा पङ्क्तिः व्याख्यायाः इत्थम् आसीत्। निरोचत इति नीरुक् रुचदीप्तौ क्विप् दीर्घः इति। ततः परम् अधुना पङ्क्तिः वर्तते। ऋचिन् सहते इति ऋतीषट् इति अस्माभिः तत्र निर्मातव्यं वर्तते। एवं तर्हि तत्र ऋतिः या वर्तते तां सहते। ऋतिः इत्यस्य अर्थः तु यद्यपि ऋतम् इत्यस्य शब्दस्य अर्थः भवति यथा अन्तःकरणे सत्यं भवति तद्वदेव तस्य प्रकटनम् अथवा सत्यस्य एव तत्र अर्थान्तरं भवति। परन्तु क्तिन्नान्तस्य ऋतिः इति शब्दस्य अर्थः द्रष्टव्यः। कल्याणम् इत्येव। अन्येपि अर्थाः वर्तन्ते। वर्त्म, जुगुप्सा, स्पर्धा, गमनम्, अशुभम् एतादृशाः बहवः अर्थाः तत्र दृश्यन्ते। शत्रौ अपि वर्तते इति निरुक्तिः तत्र दृश्यते यजुर्वेदादिषु इति शब्दकल्पद्रुमे यद्विवेचनमस्ति ऋतिशब्दमादाय तद्मया उक्तम्। अस्तु, तत्र विद्यमानं कञ्चन अपि प्रकरणानुरोधेन अर्थं गृहीत्वा अथवा प्रसङ्गानुरोधेन अर्थं गृहीत्वा षट् इत्येव ऋतिषट् इति उदाहरणं साधयितुं शक्यते।
तर्हि ऋतिं सहते इति विग्रहे ऋति अम् इति पूर्वपदत्वे सति शहमर्षणे इति धातोः क्विप् इति प्रत्ययः। एवं किल? तदेव अन्येभ्योऽपि दृश्यते इति उक्तैः प्रकारैः तत्र क्विप् प्रत्ययः विधातव्यः। ततः उपपदसमासः प्रातिपदिकसंज्ञा सुबुलुक् किमवशिष्यते? ऋति सः इति लभ्यते। ततः अत्र पूर्वपदात् संज्ञायामगः इत्यस्मात् सूत्रात् षत्वम् अग्रे वक्ष्यति। ततः पूर्वं कथयन्नस्ति व्याख्याता होढः, नाम अत्र हकारस्य ढकारः भवति इति। ढकारे सति किं लभ्यते? ऋति सढ् इति। ततः कथयन्नस्ति व्याख्याता सात् पदाद्योः इति षत्वनिषेधे प्राप्ते पूर्वपदात् संज्ञायामगः इति षत्वम् इति हरदत्तः, नाम सात् पदाद्योः इत्यनेन अत्र षत्वस्य निषेधः प्राप्तः। षत्वनिषेधविधायकम् एकं सूत्रं किञ्चन सात् पदाद्योः इति। तस्य निषेधः अपि अत्र तेन षत्वनिषेधः अत्र प्राप्तः, परन्तु पूर्वपदात् संज्ञायामगः इत्यनेन षत्वं पुनः भवति इति हरदत्तः। हरदत्तः नाम काशिकाग्रन्थस्य व्याख्याता। तत्रापि काशिकाग्रन्थस्य प्रसिद्धा व्याख्या या वर्तते पदमञ्जरी, तस्याः व्याख्यायाः कर्ता कः? हरदत्तः। सः एवम् अत्र षत्वं प्रतिपादयति। सुषामादित्वाद् इत्यपरे सुषामादिषु च इति अस्माभिः तत्र षत्वविधानं पठितम् अस्मिन्नेव प्रकरणे यद् तेन अत्र षत्वं नाम सुषामादिगणे अस्य शब्दस्य अन्तर्भावं विधाय षत्वं विधेयम् इति केचन अन्ये अपरे विद्वांसः तथा कथयन्ति इत्यर्थः। आं, तर्हि का स्थितिः अस्ति? तत्र ऋति सः, ऋति सढ्, होढ इत्यनेन ढकारः कृतः, ऋति सढ्, तदनन्तरं तस्य जष्ट्वं जनां जषोन्ते इत्यनेन जष्ट्वं भविष्यति। ऋति षड्, तदनन्तरं विकल्पचर्त्वेन ऋति षट्। ऋति इत्यस्य दीर्घः अपि कर्तव्यः खलु, मुख्यं कार्यं तु तदस्ति अस्माकं। दीर्घः केन? पठ्यमानेन सूत्रेण। न हि वृत्तिवृषि व्यधि रुचि सहि इत्यादिना सूत्रेण दीर्घः कर्तव्यः। सः उक्तः एव पूर्वं, व्याख्यात्रापि उक्तः एव, सः मर्षणे क्विप् दीर्घः, अतः ऋति षट् इति रूपं सिद्ध्यति। समीचीनम्। अस्तु, अग्रे गच्छामः। अग्रे कः धातुः दृश्यते? तनिषु, अर्थात् तनि इति धातुः वस्तुतः तनु इति भवति। अत्र इकानिर्देशः कृतः वर्तते। तनुविस्तारे इति धातुः भवति। कथयति व्याख्याता परितनोति इति परीतत् इति। परितः तनोति, परितः विस्तारयति, परितः विस्तारं करोति यः, सः परीतत् इति भवति। तर्हि अत्र परि इति उपसर्गपूर्वकात् तनुविस्तारे इति धातुः स्वीक्रियते। तस्मात् कृतसंज्ञकः क्विप् इति प्रत्ययः क्रियते। का स्थितिः जायते? तत्र परि तन् इति प्रयोगः साधनीयः वर्तते, परितत् इति। तर्हि परितन् क्विप्, क्विपः सर्वलोपः भवति। ततश्च अग्रे किं कथयति व्याख्याता? गमः क्वौ इत्यत्र गमादिनाम् इत्युपसङ्ख्यानात् अनुनासिकलोपः, नाम गमादिनाम् अनुनासिकलोपः वक्तव्यः इति गमः क्वौ इत्यत्र पठ्यते। एवं किल? तत्र गमः क्वौ सूत्रमेव अस्ति खलु, षष्ठाध्यायस्य चतुर्थपादस्य 40 सूत्रं भवति।
तत्रैव इदं वार्तिकं पठ्यते। सूत्रं कथं वर्तते? अनुनासिकलोपः स्यात्। सूत्रस्य अर्थः तत्र पूर्णतया अर्थश्चेत् गमः क्वौ परतः नाम गमधातोः क्विपि परतः अनुनासिकलोपो भवति इत्युच्यते। तत्र गमादीनामिति वक्तव्यम् इति वार्तिकेन तनुधातोः अपि गमादिषु अन्तर्भावं कृत्वा क्विपि परतः अनुनासिकलोपः उच्यते। तत्र कौमुद्यामपि अग्रिमेषु प्रकरणेषु कृदन्तेषु एतेन वार्तिकेन एव तत्र अनुनासिकलोपः वक्ष्यते। तत्रापि परीतत् इति रूपं साधयिष्यामः वयं। क्व गमः क्वौ इति सूत्रे यद्वार्तिकं पठ्यते गमादीनाम् उपसङ्ख्यानम् इत्यनेन। समीचीनं। ततः तत्र किं करिष्यते? अनुनासिकस्य लोपः जातः तर्हि गमादीनाम् उपसङ्ख्यानं नाम इत्यनेन वार्तिकेन अनुनासिकस्य लोपः जातः। का स्थितिः? तत्र परि ता क्विप् तत्र प्रत्ययलक्षणत्वेन आदाय तत्र वर्तते, लुप्तः यद्यपि सः, अतः एव तत्र अग्रे कथयति तुक् इति। नाम तत्र ह्रस्वस्य पिति कृति तुक् इत्यनेन तुगागमः भवति खलु। ह्रस्वः कः वर्तते? त इति यः लब्धः वर्तते। अतः तुकः किम् अवशिष्यते? त इति वर्णः अवशिष्यते। अतः परि त त अन्त्यः त वर्णः त इत्यस्य सुप्रत्ययः। तत्र दीर्घः अपि कर्तव्यः खलु। कथयति अग्रे दीर्घः केन? न हि वृति वृषि व्यधि रुचि सहित निषुक्वौ इत्यनेन दीर्घः। अतः परीतत् इति सिद्ध्यति। तदेव परितत् इत्यस्मात् प्रत्ययं विधाय ततः स्वादिकार्याणि कृत्वा, स्वादिकार्याणि नाम सस्यऋत्वविसर्गे सति तत्र नैव सोः हल्ङ्यादिना लोपे सति, हल्ङ्याभ्यो दीर्घातुसुतिस्पृक्तं हल् इत्यादिना लोपे सति परीतत् इति उदाहरणं सिद्ध्यति। समीचीनम्। आम्। ततः अग्रे किं कथयति? व्याख्याता तु पटुरुक् शब्दे किञ्चन विचारं करोति, तत्तु अग्रे द्रक्ष्यामः। ततः पूर्वं मूले किमपि अस्ति वा? आम्, अस्ति। प्रत्युदाहरणं चर्च्यते। मूले पश्यन्तु। क्वौ इति किं? परिणहं नाम क्विपि परतः एव दीर्घो भवति। क्विभिन्नः प्रत्ययः यदि परतः तर्हि तु इदं न भवति। किं न भवति? दीर्घो न भवति। एवं किल? तत्र परिणहम् इत्यत्र परि उपसर्गात् परः नः इति धातुः, अणः बन्धने इति धातुः, तस्य नः इति अवशिष्यते। तस्मात् ल्युट् प्रत्ययः कृतः वर्तते। ल्युटः यु अवशिष्यते, तस्य स्थाने अनादेशः भवति। परि नः अन परिनहन एवं किल? ततः णत्वं भवति। परिणहन सु अं पूर्वरूपादिकं कृत्वा परिणहनम् इति रूपं भवति। अत्र नः इति धातुः तु वर्तते, एवं किल? परन्तु ततः परः क्विप् इति प्रत्ययः नास्ति, ल्युट् इति प्रत्ययः अस्ति। अतः एव अत्र परि इत्यस्य दीर्घोऽपि न भवति इति अर्थः। समीचीनम्। अग्रे कथयति, मूले कथयति विभाषा पुरुषे इति सूत्रं पूर्वं पठितं किल? आम्, तत्र कदादेशः पठितः किल अस्माभिः? विभाषा पुरुषे तदेव कौमुदीसङ्ख्या 1032 एवं किल? कोः का इत्यादेशः इति, कोः स्थाने का आदेशः विकल्पेन भवति। का पुरुषः कुपुरुषः इति रूपद्वयं साधितं भवतु। इदानीम् अग्रिमः विचारः यः अस्ति तस्य अवतरणिकां व्याख्यायां पश्यामः।
अस्तु, किं कथयति? अथ पटुरुक् तिग्मरुक् इत्यादौ दीर्घम् आशङ्क्य आह इति प्रयोगः कश्चन कः? पटुरुक् तिग्मरुक्। रुच् धातुमादाय अस्माभिः किं रूपं निर्मितमत्र? नीरुक् इति स्मर्तव्यं। रुच् इति रुचि, रुच दीप्तौ इति खलु धातुः स्वीकृतः, क्व नीरुक् इति। तादृशः एव धातुः अत्रापि वर्तते, क्व पटुरुक् अथवा निग्मरुक् इत्यत्र। तर्हि तत्र कथयति अथ पटुरुक् तिग्मरुक् इत्यादौ दीर्घमाशङ्क्य आह। किमाह? विभाषेति। नाम विभाषापुरुषे इति यत् सूत्रम् अस्माभिः पूर्वं पठितं किल, तस्मात् सूत्रात्। अष्टाध्याय्यां तत् सूत्रं क्व वर्तते इति चेत् तदेव अस्मिन्नेव पादे षडुत्तरशततमं सूत्रं भवति वा न वा? कथयति तस्मात् सूत्रात् विभाषा इति अनुवर्तते। मूले पश्यन्तु, विभाषा पुरुषे इत्यतः मण्डूकप्लुत्या विभाषा इत्यनुवर्तते। पश्यन्तु, विभाषा पुरुषे। एतदनन्तरम् अष्टाध्याय्यां कथं सूत्राणि? कवञ्चोष्णे पतिच्छन्दसि पृषोदरादीनि यथोपदिष्टं सङ्ख्याविसाय पूर्वस्याह्नस्याह्नन्यतरस्याङ् ढलोपे पूर्वस्य दीर्घोणः स हि वहोरोदवर्णस्य साढ्यै साढ्वा साढेति निगमे। तदनन्तरं संहितायां ततः कर्णे लक्षणस्याविष्टाष्टपञ्चमणिभिन्नच्छिन्नच्छिद्रस्रुवस्वस्तिकस्य तदनन्तरम् अत्र न हि वृत्ति वृषि व्यधिरुचिसहितनिषु क्वौ इति सूत्रं वर्तते। अर्थात् विभाषापुरुषे इत्यतः अनन्तरं न हि वृषि इत्यतः च पूर्वं 12 सूत्राणि वर्तन्ते। अतः कथं ततः विभाषा अत्र आगच्छेत्? तदर्थं किमुक्तं? मण्डूकप्लुत्या। यथा मण्डूकः प्लुतिं कृत्वा नाम कूर्दनं कृत्वा तत्र कञ्चन दीर्घम् अपि भूभागम् उल्लङ्घ्य तत्र स्थानान्तरं प्राप्नोति, तद्वद् अत्रापि मण्डूकवत् कूर्दनं कृत्वा विभाषापुरुष इत्यतः विभाषा इति पदम् अत्र साक्षात् आगतम्। अतः विभाषा इति एकः मण्डूकः अस्ति अस्माकम् अत्र प्रकरणे। अस्तु, किं साध्यते तया अनुवृत्त्या इति चेत् कथयति इति मण्डूकप्लुत्या विभाषा इत्यनुवर्तते। अग्रे किं कथयति तत् पश्यन्तु। मूले एव सा च व्यवस्थिता। व्यवस्थितविभाषा अस्माभिः पठिता किल, वयं तत्र शृण्वन्तः एव स्मः। यथा तत्र नवेति विभाषा इति सूत्रपठनवेलायां तु विस्तरेण तत्र प्राप्तविभाषा अप्राप्तविभाषा प्राप्ताप्राप्तविभाषा इति पठ्यते, अथवा उभयत्र विभाषा इति पठ्यते। तत्रैव यदि भवन्तः आरम्भात् पाठान् शृण्वन्तः सन्ति तर्हि तत्रैव अस्माभिः व्यवस्थितविभाषाविषये अपि उच्यते। अन्यथा सन्धिप्रकरणे तत्र अवङ्स्फोटायनस्य इत्यत्र गवाक्ष इति रूपाणां साधनवेलायामपि व्यवस्थितविभाषाविषये उच्यते। अस्तु, तर्हि एषा अपि विभाषा अत्र व्यवस्थितविभाषा स्वीक्रियते लक्ष्यानुरोधेन। अस्तु, किं तेन गतिकारकयोः एव इति, नाम तया व्यवस्थितविभाषया कः नियमः क्रियते, का व्यवस्था क्रियते? नाम गतिकारकयोः एव दीर्घः भवति। अस्माभिः पूर्वं यानि अपि उदाहरणानि दृष्टानि तेषु पश्यन्तु। उपानत् इत्यत्र उप इति गतिसंज्ञकः वर्तते, निवृत् इत्यत्रापि नि इति गतिसंज्ञकः, प्रावृट् इत्यत्र प्र इति गतिसंज्ञकः, मर्मावित् इत्यत्र मर्म इति कारकत्वं भजते, नीरुक् इत्यत्र नि इति गतिसंज्ञकः, अभिरुक् इत्यत्र अभि इति गतिसंज्ञकः, ऋतिषट् इत्यत्र ऋति इति कारकत्वं भजते, परीतत् इत्यत्र परि इति कारकत्वं भजते। अतः गतिकारकपूर्वयोः एव अत्र दीर्घः इति व्यवस्थितविभाषया कथ्यते।
तर्हि मूले किमुक्तं गतिकारकयोः एव नेह पटुरुक् तिग्मरुक् इत्यादिषु नाम अत्र न भवति। कुतः न भवति? पश्यन्तु व्याख्यातारं पटुरोचते इति विग्रहः उभयत्र कर्तरी क्विप् नाम पटुरोचते इति विग्रहः दर्शितः क्व पटुरुक् इत्यत्र तिग्मरुक् इत्यत्रापि। अतः तत्र कथम् अत्र नाम अत्र पटु यः शब्दः वर्तते सः गतिसंज्ञकः नास्ति, न च कारकसंज्ञकः वर्तते। अतः गतिसंज्ञाभावात् कारकसंज्ञाभावात् च तस्य दीर्घो न भवति, पटूरुक् इति न भवति। एवं तिग्मरुक् इत्यत्रापि न भवति। तिग्मशब्दस्य अर्थः तीव्रः। तत्र पटुरुक् इत्यत्र तु कनिष्ठरोगेण युक्तः यः सः इति अर्थः क्वचित् टीकाकर्त्रा कृतः वर्तते। भवतु तत्र तिग्म इत्यस्य अर्थः शीघ्रम् इति उच्यमानं वर्तते। तीक्ष्णम् इत्यपि अर्थः अस्ति कोशे, तीक्ष्णं खरम् इत्यादयः अर्थाः उक्ताः वर्तन्ते। अस्तु, क्वचित् टीकायां कृतस्य अर्थस्य अनुरोधेन शीघ्रार्थः अपि तिग्म इत्यस्य दृश्यमानः वर्तते। परन्तु इदानीम् अत्र अस्ति कश्चन विचारः, नाम प्रकृते यदुक्तं किल गतिकारकयोः एव ग्रहणं कर्तव्यं, नाम तेन पटुरुक् तिग्मरुक् इत्यत्र गतिकारकत्वं नास्ति कस्य गतित्वं तु नास्ति सुतरां, परन्तु कारकत्वमपि नास्ति इति उच्यते। एवं किल व्याख्याता अत्र अधिकं न प्रकाशयन् अस्ति। पश्यामः किं कथयति। उभयत्र कर्तरि क्विप् पूर्वपदयोः गतिकारक कथयन् अस्ति उभयत्र कर्तरि क्विप्। अस्तु, पूर्वपदयोः गतिकारक अन्यतरत्वाभावात् न दीर्घः, नाम गतित्वमपि नास्ति कारकत्वमपि नास्ति कस्य, पटु अपि च तिग्म इत्यनयोः। अग्रे कथयति व्यवस्थितविभाषाश्रयणे व्याख्यानमेव शरणम्। अत्र व्यवस्थितविभाषा या आश्रियमाणा वर्तते तत्र तु व्याख्यानमेव शरणम् अस्ति इति कथयति। अत्र शेखरकृता किमपि उक्तं वा इति, यतः कारकत्वं कथं न इति प्रतिपादनीयमस्ति किल। वनगिर्योः कोटर्विंशुल नैव न हि वृतिवृषि कथयति किं कथयति पश्यामः। व्यधेः ग्रहिज्या इति सम्प्रसारणम् अस्तु व्याख्यातं, सा च व्यवस्थितेति इत्यत्र कथयन् अस्ति नागेशः। किं कथयति शृण्वन्तु। एतच्च प्रचुरलक्ष्यदर्शनात् आस्थितम् इति, नाम एवं रीत्या लक्ष्यं दृश्यते, किं पटुरुक् तिग्मरुक् इति। केचित्तु यथोपदिष्टम् इति अनुवृत्य अन्यत्र तं वारयन्ति, एभ्य एव कृतदीर्घेभ्य एव न, तत्तु अग्रिमसूत्रे प्रविष्टः। परन्तु तदेव कारकाभावः कथम् इत्यत्र किञ्चित् अस्ति चर्चनीयम्। अतः तदर्थं सकृतकाशिका अपि द्रष्टव्या। काशिकायां पश्यन्नस्मि। आम्, काशिका दृष्टा। काशिकायां तत्र मूले तु अयं विचारः नास्ति, परन्तु काशिकायाः यानि उदाहरणानि सन्ति तेषु उदाहरणेषु अपि गतिकारकपूर्वपदत्वमेव दृश्यते। तत्र
न्यासः इति या व्याख्या वर्तते तस्याः व्याख्याता जिनेन्द्रबुद्धिमहोदयः कथयति किम् गतिकारकयोः एव इष्यते इति तदर्थं विभाषा पुरुषे इत्यतः विभाषाग्रहणम् अनुवर्तते सा च व्यवस्थितविभाषा विज्ञेया इति तत्र उच्यते। तस्य अनुकरणमत्र दीक्षितेन कृतं वर्तते। अस्तु, तत्र उदाहरणानि तु न दत्तानि केन जिनेन्द्रबुद्धिना, न च काशिकायां मूले उदाहरणानि दत्तानि, नाम प्रत्युदाहरणानि न दत्तानि सन्ति, क्षन्तव्यः। उदाहरणानि तु सन्ति, परन्तु प्रत्युदाहरणानि न सन्ति। तर्हि गतिकारकयोः एव इति यदुच्यते तर्हि तत्र इदानीम् आगच्छन्तु एतदुदाहरणं प्रति। किं पटुरुक् तिग्मरुक् इति, तत्र विग्रहः कथं दर्श्यमानः वर्तते, पटु रोचते इति विग्रहः दर्श्यमानः वर्तते। तर्हि पटु इति तत्र कारकत्वं नास्ति इति अभिप्रायः खलु निर्गच्छति इति चेत् कारकत्वं कुतः नास्ति, यतः तत्र नाम तत्र रुच् धातुः यः वर्तते सः अकर्मकः अस्ति एकं तु। तत्र पटु इति अस्माभिः कर्मत्वेन स्वीकर्तुं न शक्यते। तर्हि कर्मत्वेन यदि न स्वीक्रियेत तर्हि कर्तृत्वेन वा स्वीकर्तुं शक्यते खलु। यथा हरये रोचते भक्तिः इति, तत्र हरिः तु भवति सम्प्रदानरूपः, भक्तिः भवति कर्त्री इति। तद्वत् तत्र भक्तेः कर्तृत्वम् आयाति। अत्रापि तथैव नाम तादृशी अपि विवक्षा अस्य उदाहरणस्य अस्ति वा तत्तु द्रष्टव्यं। यतः पटु रोचते, कस्मै रोचते, सः तु अन्यः कश्चन भिन्नः, एवं खलु। रुचधातु सकर्मकस्तु नास्ति इति तु स्पष्टं। तर्हि सकर्मकत्वात् कर्मत्वं तु अस्य न स्यात्, कस्य, पटु इत्यस्य, एवं किल। अथवा तिग्म रोचते, तिग्मं रोचते इति वा यद् उदाहरणान्तरं दत्तं, तस्य उदाहरणस्यापि तत्र सङ्गतिः द्रष्टव्या। यथा रुच् धातुः तु अत्र अकर्मकः एव वर्तते, रुजेव च अत्र स्वीकर्तव्यः, रुज् इति तु न स्वीकर्तव्यः, कर्तुं शक्यते। कुतः, यतः तत्र सूत्रे रुच् इति धातोः एव पाठः वर्तते इति कृत्वा, एवं किल। अतः अत्र कर्तृत्वमपि यदि आयाति, कर्तृत्वं यदि आयाति तर्हि समासः कथम् इत्यपि खलु जिज्ञासा जायते। कर्तृत्वमपि आयाति तर्हि समासः कथं वक्तव्यः अत्र। नाम रुच् धातुः क्विप् इत्यादि प्रत्ययः, पटु इति उपपदपूर्वकत्वात् रुच् धातुः क्विप् प्रत्ययः वक्तव्यः, तर्हि समासव्यवस्था अपि तत्र चिन्तनीया। समीचीनं। यतः पटुः रोचते इति पटुरुक्, तर्हि पटुरुक् कश्चन अस्ति खलु, सः पटुरुक् कः तर्हि, पटौ यस्य रुचिः इति वा अथवा कथं, नाम अत्र विग्रहः किञ्चित् स्पष्टः नास्ति, एवं किल। तत्त्वबोधिनीकारः अपि अत्र किमपि कथयति वा, नैव किमपि कथयति। अस्तु, तर्हि अस्तु, यावत् शक्यं वयं स्वबुद्धिसामर्थ्येन प्रयत्नं कुर्मः। भाष्ये तु इदं सूत्रं न व्याख्यातं, परन्तु तदेव काशिकायामपि जिनेन्द्रबुद्ध्या तत्र एषः विचारः उच्यते, यः विचारः लक्ष्यानुरोधेन अत्र साधितः वर्तते दीक्षितेन जिनेन्द्रबुद्धेः वचनानुसारम्। अस्तु, तर्हि आगच्छन्तु तं विचारं प्रति एव आगच्छन्तु, तत्रैव विचारयामः। तर्हि रुच् धातुः यः वर्तते सः धातुः तत्र अकर्मकः। अकर्मकः चेत् पटु इति सूत्रां कर्म न भवितुमर्हति। कर्म नास्ति चेत् तस्य कारकत्वं नास्ति। अस्तु, कारकत्वं नास्ति यदि, तर्हि कर्तृत्वं वा स्यात्। कर्ता तु कारकं भवत्येव, कर्तुः कारकत्वं भवत्येव, एवं किल। अतः तत्र कर्तृत्वे सति अपि
न कर्तृत्वे सति तस्य कारकत्वम् आयाति इति कृत्वा कथं तत्र अयं निषेधः अथवा व्यवस्थितविभाषया तत्र एषः नियमः तत्र कथं प्रवर्तेत कः गतिकारकयोरेव अथवा तर्हि प्रकारान्तरेण अत्र समन्वयनं कथम् अथवा कारकेषु अपि क्वचिदेव क्वचिन्न इत्यपि व्यवस्थितविभाषायाः कार्यं भवति लक्ष्यानुरोधेनैव प्रवृत्तिः कारकेषु अपि क्वचिदेव क्वचिन्न इति वा तत्र समन्वयनं कर्तव्यम् अतः अत्र पटु इति अथवा तिग्मम् इति कारक पूर्वत्वे सति अपि तत्र दीर्घनिषेधः वक्तव्यः इति एवं खलु अत्र दीर्घः न भवति कारकत्वे सत्यपि अत्र दीर्घः न भवति इति व्यवस्थितविभाषया एव अत्र व्यवस्था ज्ञातव्या इति अथवा अन्यः उपायः यः नागेशेन उक्तः पश्यन्तु नागेशेन यः उपायः ध्वनितः तत्र किञ्चित् बुद्धिं कुर्वन्तु यदि एतादृशविचारणे व्यवस्थितविभाषा स्वीकारे तत्र नाम तस्य कर्तृत्वं कथम् अथवा न वा अथवा व्यवस्थितविभाषया क्वचित् पूर्वपदस्य कर्तृत्वे सत्यपि दीर्घनिषेधः भवति अन्यत्र तु दीर्घः भवत्येव इति यदि व्यवस्थितविभाषया एव यदि एतावान् अर्थः गृह्यते तत्र तर्हि तु अस्तु व्यवस्थितविभाषया एव निर्वाहः क्रियेत परन्तु तत्र तादृशविचारे यदि सन्तुष्टिर्नास्ति तर्हि नागेशेन उक्तं पश्यन्तु किं केचित्तु यथोपदिष्टम् इति अनुवृत्य अन्यत्र तं वारयन्ति तं कं दीर्घं वारयन्ति नाम प्ररोदरादीनि यथोपदिष्टम् इत्यतः यथोपदिष्टम् इत्यस्य नाम अस्य यथा उपदेशः कृतः वर्तते तथा साधुत्वम् अङ्गीकर्तव्यम् इति अतः नाम यथोपदिष्टमिति अनुवृत्त्या नाम तस्य पदस्य अनुवर्तनेन तत्र तदेव नाम प्ररोदरादिगणे अन्तर्भावः भवति इत्यर्थः अतः तत्र दीर्घः यः वर्तते नाम कारकत्वे सति तदेव नागेशस्य मनसि अपि एते सर्वेपि प्रश्नाः आसन् अतः सः अन्येषामपि अत्र एवं रीत्या उद्धरणं दत्तवान् अतः तत्र किं कृतवान् एषः नाम अन्येषां मतानि अपि आरोढ्य उक्तवान् नाम प्रचोदरादिगणे अन्तर्भावात् तत्र कारकपूर्वपदत्वे सत्यपि तस्य दीर्घः न भवति कुतः यथोपदिष्टं शिष्टैः यथा उपदिष्टं तथा आम् शिष्टैः क्व प्रयुक्तम् इति तु द्रष्टव्यं पटुरुक् तिग्मरुक् इत्यादीनि उदाहरणानि क्व सन्ति इति तु द्रष्टव्यं परन्तु शिष्टैः प्रयुक्तानि एव स्युः अतः एव एतैः विद्वद्भिः तत्र विचारः क्रियमाणः वर्तते खलु काशिकाव्याख्यात्रा अपि दीक्षितेन अपि नागेशेन अपि च अतः काशिकायाः व्याख्यातुः अयं ध्वनिः उत्थितः अस्ति वस्तुतः व्याख्यातुः सकाशात् अयं ध्वनिः उत्थितः अस्ति अतः अवश्यं तत्र प्राचीनग्रन्थानां महत्त्वं वस्तुतः यदि कथयामि तत्त्वं तु इदम् अस्ति एते नव्याः कुतः निर्मिताः अभूवन् ग्रन्थाः अथवा नव्यानां कृते विचाराय सामग्री कुतः लब्धः इति चेत् प्राचीनेभ्यः ग्रन्थेभ्यः काशिकायाः व्याख्याता जिनेन्द्रबुद्धिः तेन अत्र इदम् उक्तं सः दृष्टवान् भोः यत् काशिकायां तु सर्वत्र तत्र पूर्वपदत्वेन कारकत्वम् अथवा प्रादीनामेव दर्शनं जायमानं वर्तते कारकाणाम् अथवा प्रादीनामेव दर्शनं जायमानम् अस्ति इति दृष्टं तेन अतः तेन व्याख्यायां स्वपक्षात् लिखितम् अत्र तदेव नाम गतिकारकयोः इत्येव इष्यते इति विभाषापुरुष इत्यस्मात् विभाषा इति व्यवस्थितविभाषा तत्र विज्ञेया इति व्यवस्थितविभाषया कारकपूर्वकत्वे सत्यपि क्वचित् भवति क्वचिन्न भवति लक्ष्यानुरोधेन इत्यपि व्यवस्थितविभाषायाः कार्यं भवति अतः एतावान् विचारः अत्र वस्तुतः विशिष्टः एषः विचारः तथापि मया किञ्चित् यथामति ग्रन्थान् आलोड्य अत्र कथितं भवन्तः अपि यदि शेखरादीन् ग्रन्थान् पश्यन्ति तर्हि निश्चयेन तत्र स्फुटतायै अयं विषयः भवतां स्यात् अस्तु तर्हि इति एतावान् विचारः अत्र कृतः अभूत् अतः एव अत्र अस्माकं प्रकृते व्याख्यात्रापि उक्तमेव किं व्यवस्थितविभाषाश्रयणे व्याख्यानमेव शरणं नाम व्याख्यानमेव तत्र कर्तव्यम् इति व्याख्यानञ्च लक्ष्यानुरोधानुसारं तावदेव अतः इति अभिप्रायः अस्ति मूले उक्तायाः अस्याः पङ्क्तेः कस्याः विभाषापुरुषे इत्यतः मण्डूकप्लुत्या
विभाषा अनुवर्तते सा च व्यवस्थिता तेन गतिकारकयोरेव नेह पटुरुक् तिग्मरुक् इत्यादि। अस्तु, एतावान् विशेषः अस्मिन् सूत्रे न हि वृत्तिवृद्धिव्यधि रुचिसहितनिषुक्वौ इत्यत्र। अधुना वयम् अग्रिमं सूत्रं प्रवेक्ष्यामः। अग्रिमं सूत्रं भवति वनगीर्योः संज्ञायां कोटरकिंशुलुकादीनाम् इति। वनगीर्योः इत्यत्र सप्तमी विभक्तिः वर्तते, द्विवचनञ्च वर्तते। इतरेतरयोगद्वन्द्वः अस्ति। कथं? वनञ्च गिरिश्च वनगिरी तयोः वनगिर्योः इति। अग्रिमं पदं संज्ञायां। संज्ञाशब्दस्य सप्तमी विभक्तेः एकवचनं भवति, भवन्तः जानन्ति। ततः कोटरकिंशुलुकादीनाम् इति। तत्र कोटरश्च किंशुलश्च कोटरकिंशुलकौ इति। तौ आदी येषां ते कोटरकिंशुलुकादयः। गणद्वयमत्र विवक्षितमस्ति, तत्स्मर्तव्यं। कोटरादिगणः एकः वर्तते, अपि च किंशुलुकादिः कश्चन अन्यः गणः वर्तते। एवं किल? तत्र गणपाठं सकृत् अत्र वयं पश्यामः। अचिरेण वदामि। कोटरादिगणे एते शब्दाः पठिताः वर्तन्ते। कोटर, मिश्रक, सिद्ध्रक, पुरग, सारिक अथवा शारिक इति कोटरादिः गणपाठं यदि पश्यामः। एवं च किंशुलुक, शाल्वनभ्र, नड, अंजन, भंजन, लोहित, कुक्कुट इति किंशुलुकादिः एते शब्दाः तत्र वर्तन्ते। भवन्तः अपि अधिकस्पष्टतायै गणपाठम् उद्घाट्य द्रष्टुं शक्नुवन्ति, अथवा गणपाठं द्रष्टुं शक्नुवन्ति। अस्तु, एते तत्र शब्दाः। अग्रे किमुक्तं? तावदेव। षष्ठीविभक्तेः बहुवचनान्तं भवति। किं? कोटरकिंशुलुकादीनां नाम एतेन पदेन कोटरादिगणे पठिताः शब्दाः अपि गृहीताः भवन्ति, किंशुलुकादिगणे पठिताः शब्दाः अपि गृहीताः भवन्ति इत्यर्थः। समीचीनं। किं कथयति? व्याख्यातारम् अनुसरामः। वनगिर्योः इति सप्तमी। वनगिर्योः इति सप्तमी उक्ता एव। कोटरश्च किंशुलुकश्च कोटरकिंशुलुकौ तौ आदि येषाम् इति विग्रहोऽपि उक्तः। अग्रे आयान्तु। कोटरादीनां किंशुलुकादीनां चेति लभ्यते। सत्यं लभ्यते। यथासङ्ख्यम् अन्वयः, नाम यथासङ्ख्यम् अत्र अन्वयः वर्तते। नाम तत्र वनशब्दस्य अन्वयः, सम्बन्धः क्व? कोटरादिगणेन सह वर्तते। गिरिशब्दस्य अन्वयः अथवा सम्बन्धः क्व? किंशुलादिगणेन सह वर्तते, अथवा किंशुलुकादिगणे अन्वेति। कः शब्दः? गिरि इति शब्दः। गिरि इति शब्दः इति। कुतः अयं नियमः ज्ञायते? तदेव यथासङ्ख्यमनुदेशः समानाम् इति परिभाषाबलात्। तदाह कोटरादीनामित्यादिना मूले आह। मूले किमाह तत् पश्यन्तु। सूत्रार्थं कोटरादीनां वने परे, नाम कोटरादयः सन्ति ये शब्दाः, तेभ्यः परतः यदा वन इति शब्दः भवति तदा, अपि च किंशुलुकादीनां गिरौ परे, नाम किंशुलुकादिगणे पठिताः शब्दाः तेभ्यः अथवा किंशुलुकादिगणपठितात् शब्दात् परः यदा गिरिशब्दः भवति तदा दीर्घः स्यात्। कदा? संज्ञायां गम्यमानायां, नाम संज्ञा गम्यमाना स्यात् तत्र इति स्मर्तव्यं। संज्ञायां गम्यमानायाम् एव एषा व्यवस्था, नान्यथा इति। नाम कोटरादीनाम् उदाहरणे स्पष्टीभविष्यति। एवं किल?
अग्रे कथयति पुरगावणम् इत्युदाहरणानि वक्ष्यन्ते। पुरगावणम् इत्यादीनि उदाहरणानि अग्रे अस्माभिः साधनीयानि सन्ति, तानि वक्ष्यन्ते। तत्र कथयति तत्र णत्वविधिं दर्शयति। णत्वविधायकं सूत्रं दर्शयति। किम्? इदानीं णत्वप्रकरणे प्रवेशः कर्तव्यः। वनगिर्योः संज्ञायां कोटरकिंशुरुकादीनाम् इत्यस्य सूत्रस्य तत्र उदाहरणम् अवगतं खलु, नाम अर्थः अवगतः किल, अतः तत्सम्बद्धं णत्वविधायकं यत् सूत्रं वर्तते तत् सूत्रम् इदानीम् अवगन्तव्यम् अस्ति, पठनीयम् अस्ति। तदनन्तरम् अस्माभिः वनगिर्योः संज्ञायां कोटरकिंशुलुकादीनाम् इत्यादीनाम् उदाहरणानां रूपसिद्धिः अग्रे करिष्यते। यतः अस्य सूत्रस्य उदाहरणेषु णत्वस्य अपेक्षा वर्तते, णत्वविधायकञ्च सूत्रम् इदानीं तत्र पठ्यते। किं तद् सूत्रं? किमुच्यते? वनं पुरगा मिश्रका सिद्ध्रका सारिका कोटराग्रेभ्यः इति। तत्र वनम् इत्यत्र प्रथमा अस्ति, व्याख्याता कथयति वनम् इति षष्ठ्यर्थे प्रथमा। कथं? व्यत्ययेन। व्यत्ययव्यवस्था च अस्माभिः पूर्वं बहुधा श्रुता पठिता ज्ञाता च वर्तते। विशेषेण तु व्यत्ययो बहुलम् इत्यत्र पठिष्यते। अस्तु, तर्हि किमुच्यते? वनमिति षष्ठ्यर्थे प्रथमा इति अभिप्रेत्य आह किमाह? वनस्य, वनशब्दस्य। अस्तु, तदपि द्रक्ष्यामः। आदौ अस्य पदच्छेदं दृष्ट्वा गच्छामः। यद्यपि व्याख्यात्रा कथयिष्यते अग्रे, सद्यः वयम् अपि समासादिकं सर्वं दृष्ट्वा गच्छामः। वनमिति प्रथमान्तम् अस्तु। पुरगा मिश्रका सिद्ध्रका शारिका कोटराग्रेभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तम्। एवं किल? कथं तत्र विग्रहः? पुरगाश्च मिश्रकाश्च सिद्ध्रकाश्च शारिकाश्च कोटराश्च अग्रे च। अग्रे अन्तिमं किम्? अग्रे च। अतः पुरगा मिश्रका साधिका, क्षन्तव्यः, पुरगा मिश्रका सिद्ध्रका शारिका कोटराग्रयः इति प्रथमविभक्तेः बहुवचनान्तं भवति। कस्य? एकारान्तस्य शब्दस्य। अत्र एकारान्तः शब्दः वर्तते। कः? पुरगा मिश्रका सिद्ध्रका शारिका कोटराग्रे इति तेभ्यः। कुतः एकारान्तता इति चेत् वक्ष्यते। तेभ्यः केभ्यः? वनं पुरगा मिश्रका साधिका मिश्रका सिद्ध्रका शारिका कोटराग्रेभ्यः इति इतरेतरयोर्द्वन्द्वसमासः भवति। तत्र पूर्वपदात् संज्ञायाम् इत्यस्य अनुवर्तनं भवति। रसाभ्यां नोनः समानपदे इत्यतः रसाभ्यां नोणः इति अनुवर्तते। अट्कुप्वाङ्नुं व्यवायेपि इति अनुवर्तते संहितायाम् इत्यस्यापि अधिकारः वर्तते। अस्तु, इदानीं व्याख्यानं प्रविशामः। किमुच्यते? वनशब्दस्येति एभ्य इति। तत्र मूले सूत्रार्थः द्रष्टव्यः। वनशब्दस्य उत्तरपदस्य, नाम वनशब्दः यः वर्तते तस्मिन् नकारः अस्ति खलु। निमित्तं तु कस्मिन् अस्ति? वनशब्दे एव अस्ति। अतः वनशब्दस्य उत्तरपदस्य एभ्यः एवणत्वं, नाम वनशब्दः यः वर्तते तस्मिन् यः नकारः वर्तते तस्य नकारस्य णकारः भवति। एभ्यः एव इत्युच्यते तत्र, नाम एतेभ्यः शब्देभ्यः एव तस्य नकारस्य णत्वं भवति इत्यर्थः। केभ्यः? पुरगा मिश्रका सिद्ध्रका सारिका कोटराग्रेभ्यः। एतेभ्यः, नाम एतेभ्यः शब्देभ्यः परे यदि वनशब्दः भवति तदा एव तस्य णत्वं भवति इत्यर्थः। व्याख्यातारं पश्यन्तु। पुरगा मिश्रका सिद्ध्रका सारिका कोटर अग्रे इत्येतेभ्यः एव परस्य
उत्तरपदस्य वनशब्दस्य नाम उत्तरपदत्वेन यः वनशब्दः तत्र स्थितः वर्तते तस्य यः नकारः तस्य णत्वम् इत्यन्वयः नाम एवं रीत्या सूत्रार्थस्य अन्वयः ज्ञातव्यः इत्यर्थः। रसाभ्याम् इत्यतः णोनः इति अनुवृत्तेः सूत्रे अग्रे इति सप्तम्यन्तस्य अनुकरणं सप्तम्यन्तस्य अनुकरणं कृतं वर्तते। अग्रे इति शब्दः वर्तते तत्र एकारान्तः गृहीतः वर्तते, सप्तम्यन्तस्य अनुकरणं विधाय तच्च अग्रे ज्ञास्यते। समीचीनम् इति तु सूत्रार्थः। उदाहरणचर्चा क्व क्रियते? उदाहरणचर्चा करिष्यते, अग्रे करिष्यते। अस्तु, अग्रे द्रक्ष्यामः। अग्रे किं कथयन्नस्ति व्याख्याता तत् पश्यामः। वनं पुरुगामिश्रगा इत्यस्य सूत्रस्य अर्थः अपि ज्ञातः। नन्विह भिन्नपदत्वात् अट्कुवाङ्नुम् इति णत्वस्य अप्राप्तेः अपूर्वविध्यर्थकत्व आवश्यकत्वात् येभ्यः एव इति कथं नियमलाभः इत्यतः आह। अयं पूर्वपक्षः किञ्चित् सम्यक्तया अवगन्तव्यः, अन्यथा किं कथयति व्याख्याता अथवा मूलस्य अभिप्रायः कः तन्न ज्ञास्यते। एवकारः कृतः खलु सूत्रार्थे, अवधानेन पश्यन्तु। किं वनशब्दस्य उत्तरपदस्य एव उत्तरपदस्य नाम वनशब्दः यः वर्तते उत्तरपदरूपः नाम उत्तरतः भवति, तस्य यदि णत्वं कर्तव्यं तर्हि सः वन इति शब्दः येभ्यः एव परतः स्यात्। येभ्यः केभ्यः नाम ये परिगणिताः के? पुरगादयः, पुरगामिश्रका इत्यादयः। अन्येभ्यः यदि परतः वनशब्दः स्यात् तर्हि णत्वं न इति नियमलाभः कथम् इति आक्षिप्यते तत्र पूर्वपक्षे अथवा अवतरणिकायां। तत्र शङ्क्यते। किं? पुनः पश्यन्तु। नन्विह भिन्नपदत्वात्, भिन्नपदद्वयं भवति। क्व? पुरगावणम् इति यद् साधनीयं तत्र पुरग इति एकं पदं भवति, तत्र दीर्घोऽपि क्रियते। ततः परतः वन इति अपरं पदं वर्तते, एवं खलु। अतः भिन्नपदत्वम् अस्ति नाम खण्डपदत्वं वर्तते, अखण्डपदत्वं नास्ति। अखण्डपदत्वं नाम समानपदत्वं, यच्च उक्तं क्व रसाभ्याम्णोनः समानपदे तदुच्यते। नाम अट्कुवाङ्नुम् इत्यनेनापि णत्वं क्व क्रियते? यत्र एकमेव पदं भवति, अखण्डपदं भवति, यथा रामेण, रामाणाम् इति, तत्रैव तत् करोति। खण्डपदत्वे सति नाम समासे तु णत्वव्यवस्थायै अन्यानि सूत्राणि वर्तन्ते। अतः किं कथयति? नन्विह भिन्नपदत्वात् अट्कुवाङ्नुं व्यवायेऽपि इति णत्वस्य अप्राप्तेः नाम तेन णत्वम् अत्र प्राप्तं न भवति इति कृत्वा अपूर्वविध्यर्थकत्व आवश्यकत्वात् नाम पूर्वं यः विधिः नास्ति, णत्वविधिः यः अत्र नोक्तः वर्तते, अतः तादृशणत्वविधेः आवश्यकत्वात् एभ्यः एव इति कथं नियमलाभः? नाम एतस्य सूत्रस्य चारितार्थ्यं तु णत्वविधाने अस्ति एव खलु, वा न वा? अतः णत्वार्थम् इदं सूत्रम् इति कृत्वा एतेन सूत्रेण एषः अतिरिक्तः अर्थः कुतः अवगम्यते? कः? यत् एभ्यः एव यदा वनशब्दः परतः भवति तदा तस्य णत्वं भवति, अन्येभ्यः परतः यदा वनशब्दः भवति तदा तस्य णत्वं न भवति, वा न वा? इति एतादृशः नियमः एतेन कथं कर्तुं शक्यते? कुतः? यतः णत्वविधानम् एतेन क्रियते। आम्, यदि पूर्वं केनचन सूत्रेण अत्र णत्वं सिद्धं भवति तर्हि तु एतस्य सूत्रस्य आरम्भस्य प्रयोजनं ज्ञायते। किं नाम येभ्यः शब्देभ्यः परतः यदा वनशब्दः भवति तदा तस्य णत्वं चेत् तर्हि एभ्यः एव, न तु अन्येभ्यः, एवं किल? एभ्यः एव णत्वं, न तु अन्येभ्यः इति तत्र तदा वक्तुं शक्नुमः यदि गतसूत्रात् केनचन तत्र एतादृशः नियमः उक्तः भवति, वा न वा? परन्तु
गतसूत्रात् तादृशः णत्वम् आदौ एव सिद्धम् अस्ति वा इति तु द्रष्टव्यं। तद्विषये अग्रे चर्चा करिष्यते इति तु द्रष्टव्यं। यतः गतसूत्रात् यदि केनापि णत्वम् आदौ एव अत्र सिद्ध्यति तदा एतेन सूत्रेण एषः नियमः वक्तुं शक्यते यत् एभ्यः शब्देभ्यः केभ्यः पुर्गादिभ्यः शब्देभ्यः परतः यदा वनशब्दः भवति तदा एव तस्य णत्वं नान्यथा इति आशयः अत्र पूर्वपक्षस्य। पुनः पश्यन्तु, अवगतं स्यात्। नन्विह भिन्नपदत्वात् अट्कुप्वाङ्नुमिति णत्वस्य अप्राप्तेः अपूर्वविध्यर्थकत्वावश्यकत्वात् एभ्यः एव इति, नाम एभ्यः एव इति यः सूत्रार्थे नियमः कृतः इति नियमलाभः कथम् इत्यत आह, नाम इति एतादृश पूर्वपक्षं पुरस्कृत्य आह नाम कथयति। किं कथयति? इह कोटरान्ताः इति। मूले पश्यन्तु, इह कोटरान्ताः पञ्च दीर्घविधौ कोटरादयः बोध्याः। कोटरान्ताः पञ्च के सन्ति? ते कोटरान्ताः पञ्च तदेव पुरगा, मिश्रका, सिद्ध्रका, सारिका, कोटरा, एते पञ्च वर्तन्ते। किमुक्तं? मूले इह कोटरान्तः पञ्च दीर्घविधौ कोटरादयः बोध्याः इति। आम्, अग्रे पश्यन्तु किं कथयति व्याख्याता। इह णत्वविधौ उपात्ताः पूर्वक, नाम पङ्क्तेः अर्थं कथयन् अस्ति तत्र। इह णत्वविधौ उपात्ताः पुरगा, मिश्रका, सिद्ध्रका, सारिका, कोटरः इत्येवं पञ्चशब्दाः त एव वनगिर्योः इति दीर्घविधौ, नाम वनगिर्योः संज्ञायां कोटरश्लोकादीनाम् इति यद् दीर्घविधिः उच्यते त एव वनगिर्योः इति दीर्घविधौ कोटरादिशब्देन विवक्षिताः इत्यर्थः। क्व तत्र कोटरादिशब्दाः ये वनगिर्योः संज्ञायाम् इति दीर्घविधौ उक्ताः ते एव अत्र विवक्षिताः सन्ति, न अन्ये। एवं खलु? नाम णत्वविधौ ये उपात्ताः सन्ति, णत्वविधिः क्व वर्तते? अष्टमाध्याये वर्तते, यच्च सूत्रमस्माभिः वनं पुरुगा मिश्रका इति पठ्यमानं वर्तते। अतः तदणत्वविधौ ये उपात्ताः नाम गृहीताः ये पञ्चशब्दाः ते एव वनगिर्योः दीर्घविधौ कोटरादिशब्देन विवक्षिताः सन्ति इत्यर्थः। समीचीनम्। अपि च ततः किम् इत्यतः आह, नाम यः पूर्वपक्षः अस्माभिः पूर्वमुत्थापितः वर्तते तस्य तु स्पष्टता अग्रे भविष्यति। नाम णत्वविधिः पूर्वं तु केनापि नोच्यते अतः णत्वविध्यर्थम् इदम् अस्य सार्थकता वर्तते। अतः एतेभ्यः एव वनशब्दे परतः तत्र णत्वं भवति वनशब्दस्य इत्यत्र विनिगमकं यद् वर्तते तत्तु तस्य तु रहस्यम् इतोपि अग्रे स्फुटं भविष्यति। ततः किम् इत्यत आह, किं कथयति? तेषाम् इति, नाम तेषां कृतदीर्घाणां णत्वविधौ निर्देशः नियमार्थः इति। नाम तेषां णत्वविधौ तेषां केषां कृतदीर्घाणाम् इति यद् मूले उक्तं, नाम येषां दीर्घः तत्र कृतः वर्तते तेषां णत्वविधौ, णत्वविधिः कः? वनं पुरुगा मिश्रका इति। तेषां णत्वविधौ तावत् पुरुगादिशब्दाः पञ्चदीर्घान्ताः एव निर्दिष्टाः इति। समीचीनं। कथयति? दीर्घस्तु तेषां संज्ञायामेव वनगिर्योः विहितः इति। एवं खलु? नाम एतेषां दीर्घस्तु संज्ञायामेव विहितः। कदा वनशब्दः परतः भवति, अपि च गिरिशब्दः च यदा परतः भवति तदा। इदानीं तस्य विषयस्य अत्र रहस्योद्घाटनं भविष्यति। तत्स्मरन्तु, कः यः पूर्वपक्षः इतः पूर्वमुत्थापितः आसीत् अस्माभिः प्रथमतया किं? नन्विह भिन्नपदत्वात् अट्कुप्वाङ्नुमिति णत्वस्य अप्राप्तेः अपूर्वविध्यर्थकत्व आवश्यकत्वात् एभ्यः एव इति नियमलाभः। कथं नियमलाभः इति तद् अधुना आगत्य उच्यमानं वर्तते। अतः अन्तःसम्बन्धः अत्र सूत्राणां वर्तते, तत्र अवधानं किञ्चित् भवतु। किमुच्यते? एवञ्च एतेषाम् इतः अपि प्राक्तनीं पङ्क्तिम् अवधानेन पुनः पश्यन्तु। दीर्घस्तु तेषां संज्ञायामेव वनगिर्योः विहितः। केन? षष्ठाध्याये विद्यमानेन सूत्रेण वनगिर्योः संज्ञायाम् इत्यनेन। एवञ्च एतेषाम् असंज्ञायां
दीर्घाभावात् संज्ञायाम् एव वनं पुरगा इति णत्वविधिः इति पर्यवस्यति इति अर्थः लभ्यते। एवं खलु, नाम संज्ञायां गम्यमानायाम् एव अत्र णत्वविधिः भवति। ततश्च तेषु वनशब्दनकारस्य, नाम वनशब्दस्य यः नकारः वर्तते तस्य पूर्वपदात् संज्ञायाम् अगः इत्येवणत्वे सिद्धे, नाम पूर्वपदात् संज्ञायाम् अगः इत्यनेनैव तत्र अणत्वं सिद्ध्यति खलु, सूत्रम् अस्ति। पूर्वपदात् संज्ञायाम् अगः इति सूत्रम् अस्माभिः पठ्यते पूर्वं, शूर्पणखा इत्यादिरूपाणां साधनाय, एवं किल। अतः पूर्वपदात् संज्ञायाम् अगः इत्येव णत्वे सिद्धे पुनरपि कृतदीर्घस्य पुरगादिपञ्चकस्य णत्वविधौ निर्देशः नियमार्थः सम्पद्यते इत्यर्थः इति। नाम अभिप्रायः एषः, पूर्वपदात् संज्ञायाम् अगः इत्यनेन एव अत्र णत्वं सिद्ध्यति, क्व पुरगावणम् इत्यादिषु। तथापि कृतदीर्घस्य पुरगादिपञ्चकस्य अत्र णत्वार्थं यद् ग्रहणं कृतं वर्तते, क्व वनं पुरगा मिश्रका, सः निर्देशः तु तर्हि व्यर्थः स्यात्। कुतः? यतः पूर्वपदात् संज्ञायाम् अगः इत्यनेनैव णत्वं खलु सिद्ध्यति अत्र इति चेत् व्यर्थः सन् अयं निर्देशः तत्र ज्ञापयति। इदं णत्वविधानं तत्र नियमार्थं भवति, अथवा नियमार्थः सः निर्देशः भवति इति। नाम कृतदीर्घस्य पुरगादिपञ्चकस्य णत्वविधौ निर्देशः, नाम एतेषां णत्वं भवतु इति एतादृशः विधिः यः क्रियते, यः निर्देशः अत्र दीयमानः वर्तते, सः नियमार्थः भवति इति। नियमः कः? नियमः सः एव यः सूत्रे उक्तः। कः? वनशब्दस्य उत्तरपदस्य एभ्यः एव णत्वं भवतु इति। नाम एतेभ्यः शब्देभ्यः एव तत्र णत्वं भवतु, न तु अन्येभ्यः। तत्र इदमेव तत्र विवक्षितं। नाम अत्र पूर्वपदात् संज्ञायाम् अगः इत्यनेनापि तत्र णत्वस्य सिद्धिः भवितुम् अर्हत्येव खलु। कुतः तत्र इदम् आरब्धव्यं? नाम वनं पुरगा इति णत्वाय णत्वं कुतः आरब्धव्यम् इति चेत् आरम्भसामर्थ्य सिद्धे सत्यारभ्यमाणः विधिनियमाय भवति इति अस्माभिः पठितमेव अस्ति खलु। पूर्वमेव णत्वं सिद्धं, तर्हि एतेन किं ज्ञायते? एतेन ज्ञायते नाम वनशब्दः यदा एतेभ्यः एव परतः भवति, केभ्यः? पुरगा मिश्रका सिद्धका सारिका कोटराग्रेभ्यः एव यदा परतः भवति तदा एव णत्वं, नान्यथा इति ज्ञायते। एवं किल। अतः एतावता विवेचनेन तद् इदं नाम इदं ज्ञातं भवति। तदेव मूलस्य अभिप्रायः अयमेव अस्ति। किम्? इह कोटरान्ताः पञ्च दीर्घविधौ कोटरादयः बोध्याः। एवं खलु। पञ्चके पुरगा मिश्रका सिद्धका सारिका कोटरा इति अग्रे शब्दः त्यक्तः वर्तते। अग्रे वस्तुतः शब्दाः तत्र षट् सन्ति आहत्य इति अवधानं कुर्वन्तु। अतः पुनः परिगणयन्नस्मि। किं? पुरगा मिश्रका सिद्धका सारिका कोटरा इति पञ्च सन्ति। षष्ठः इतोपि अस्ति एकः अग्रे, तस्य फलं तु वक्ष्यते, तदीयं फलं तु वक्ष्यते। समीचीनम्। अतः तत्र अयं नियमः क्रियते। नाम मूले या पङ्क्तिः उक्ता, नाम इह कोटरान्ताः पञ्च दीर्घविधौ कोटरादयः बोध्याः अस्तु। तदनन्तरं तेषां कृतदीर्घाणां णत्वविधौ निर्देशः नियमार्थः। नाम कृतदीर्घाणाम् अत्र णत्वविधिः यः उच्यमानः वर्तते सः नियमार्थः वर्तते। कः नियमः? अयमेव नियमः यः सूत्रार्थे उक्तः। कः? एतेभ्यः परः एव यदा वनशब्दः भवति तदा एव तस्य णत्वम्, अन्येभ्यः परः यदि वनशब्दः भवति तदा तु णत्वं न इति नियमः क्रियते। सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति। सिद्धिः केन जाता वर्तते? तदेव पूर्वपदात् संज्ञायाम् अगः, तेनैव अत्र णत्वं सिद्ध्यति स्म। तेन कथमत्र णत्वं सिद्ध्यति इति चेत् एकवारं भवन्तः पूर्वपदात् संज्ञायाम् अगः इति सूत्रं यदि पश्यन्ति तर्हि तत्र इतोपि भवतां स्फुटता स्पष्टता च भवति। समीचीनं। पूर्वपदात् संज्ञायाम् अगः इति सूत्रम् अस्माभिः प्राक्तनप्रकरणेषु पठितं वर्तते। तस्य तत्र अर्थः कः इति चेत्
पूर्वपदस्थान्निमित्तात् नस्य णः स्यात् संज्ञायां न तु गकारव्यवधाने शूर्पणखा गौरमुखा संज्ञायां किं ताम्रमुखी कन्या इति अस्मिन्नेव प्रकरणे अस्माभिः समासप्रकरणे एव अस्मिन् नाम समासाश्रयविधिप्रकरणेन समासेषु एव तत्सूत्रं पठितम् अस्ति। अतः अत्रत्यस्य विचारस्य अवगमनस्य भवतां क्लेशः एव न स्यात् इति अहं भावयामि। अतः एवं रीत्या अत्र णत्वव्यवस्था ज्ञातव्या नाम नियमः अत्र ज्ञातव्यः। अग्रे इति शब्दविषये अग्रे वक्ष्यते, तद् वयम् अग्रिमपाठे द्रक्ष्यामः। पुर्गावणम् इत्यादीनाम् उदाहरणानामपि चर्चा भविष्यति। एतावता तु सिद्धान्तमादाय एव अस्माभिः चर्च्यमानं वर्तते। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। इतः अग्रे वयं पठिष्यामः अग्रिमे पाठे। एतावता समासाश्रयविधिप्रकरणस्य तत्र पञ्चविंशः पाठः अपि सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।